काव्य सृष्टि। अवंती देशस्य राजा राज्य परिपालने दक्षः आसीत्। तस्य आस्थाने प्रसिद्धाः विज्ञानिनः कवयः च आसन्। कदाचित् सभा प्रचलति स्म। तदा केचन शास्त्रज्ञाः आत्मना निरन्तरं परिश्रमेण कृतान् प्रयोगान् संशोधनानि च राजानं निवेदितवन्तः। एतस्मात् राजा सभासदः च अतीव सन्तुष्टाः। तस्मिन् समये कश्चित् कविः शास्त्रज्ञानां यशसः कारणीभूतः राजा बृहस्पतिसदृशः इति भावं मनसि निधाय पद्यमेकं श्रावितवान्। कवेः पद्यं श्रुतवतः राज्ञः मनसि कश्चन उपायः स्फुरितः। सर्वे अपि विज्ञानशास्त्रे कार्यप्रवृत्ताः सन्तः महत्कार्यं साधयेयुः इति विषयम् अधिकृत्य विज्ञानिभिः कविभिः च सम्भूय किञ्चन काव्यं रचनीयम् इति विचिन्त्य राजा सभायां स्थितान् शास्त्रज्ञान् कवीन् च स्वचिन्तनं सूचितवान्। एतत् श्रुत्वा आश्चर्यचकितः मन्त्री राजानं किमपि वक्तुमुद्युक्तः, किन्तु राजा एतत् न लक्षितवान्, अपि तु सभाकार्यक्रमं समाप्य ततः निर्गतवान् एव सः। मासः अतीतः। शास्त्रज्ञाः कवयः च आत्मना रचितस्य पद्यस्य पठनम् आरब्धवन्तः। किञ्चित् कालाभ्यन्तरे एव सभासत्सु मन्दस्वरेण सम्भाषणम् आरब्धम्। काव्यस्य गतिः व्यत्यास्ता जाता। नवरसानां स्थितिः युक्ते स्थाने न आसीत्। शृङ्गाररसस्थाने रौद्ररसः, शान्तरसस्थाने भीभत्सरसः, करुणरसस्थाने हास्यरसः च आसन्। पद्यश्रवणम् असहमानः राजा आज्ञाप्तवान् यत् पद्यपठनं स्थगयन्तु इति। ततः सः सभां समाप्य गतवान्। तस्मिन् दिने सायङ्कालसमये राजा अन्तःपुरे उपविष्टवान् आसीत्। तदा तेन मेलितुं मन्त्री तत्र गतवान्। राजा मन्त्रिणं पृष्टवान्, अस्माकम् आस्थाने प्रसिद्धाः शास्त्रज्ञाः कवयः च सन्ति। तादृशैः रसाभासयुक्तं पद्यं रचितम्। एतस्य कारणं किम् इति? तदा मन्त्री उक्तवान्, महाराजा, यस्मिन् दिने भवान् काव्यरचनार्थं कवीन् शास्त्रज्ञान् च आज्ञाप्तवान्, तस्मिन् दिने एव एतद्विषये मम अभिप्रायं वक्तुम् इष्टवान् आसम् अहम्। किन्तु भवान् सभां समाप्य गतवान् एव। कृपया क्षन्तव्यः अहम्। एतद्विषये अहं किञ्चित् वक्तुमिच्छामि। कवित्वम् अन्यत्, विज्ञानम् अन्यत्। कश्चित् कविः कलात्मकं काव्यं स्रष्टुं शक्नोति, किन्तु कवित्वलेशः अपि यस्मिन् नास्ति, तादृशः विज्ञानी काव्यं रचयितुं समर्थः न भवति। महाभारतं व्यासमहर्षिं विना यदि अन्यः लिखितवान् स्यात्, तर्हि तस्य रूपम् अन्यत् एव अभविष्यत्। महाकविः कालिदासः शकुन्तलं यदि न लिखितवान् स्यात्, तर्हि सारस्वतलोकः कीर्तिं न प्राप्स्यत्। किन्तु एतादृशानां महाकाव्यानां रचनं न तावत् सुलभं, सामान्यैः अशक्यम् अपि। एतस्य तात्पर्यं सामान्यजनैः रचितं काव्यम् एव न इति न। तादृशानि काव्यानि श्रेष्ठतराणि न भवन्ति, किन्तु खगोलशास्त्रं वराहमिहिरेण यदि न उक्तं स्यात्, अन्यस्य कस्यचिद्वारा वा खगोलशास्त्रस्य विषयः अभविष्यत् एव। कस्यचित् काव्यस्य परिपूर्णतायां कवेः असाधारणी सर्जनशक्तिः एव महत्त्वं पात्रं निर्वहति।
विज्ञानरङ्गे तु समर्थाः शास्त्रज्ञाः सम्भूय कञ्चित् नूतनं विचारम् आविष्कर्तुम् अर्हन्ति, किन्तु काव्यं न सर्वैः सम्भूय सृज्यते इति। मन्त्रिणः वचनश्रवणात् राजा ज्ञातवान् यत् स्वस्य आस्थाने कविभिः विज्ञानिभिः च सम्भूय रचिते काव्ये काव्यत्वं किमर्थं नास्ति इति। कथा समाप्ता।